श्रीहरिहरा भिन्नता वर्णनस्तोत्रम् मार्कण्डेय प्रोक्तम्। मार्कण्डेय उवाच शिवाय विष्णुरूपाय विष्णवे शिवरूपिणे तथान्तरं न पश्यामि तेन तावदेशतः शिवम् अनादि मध्यानिधनमेतदक्षरमव्ययम् तदेव ते प्रवक्ष्यामि रूपं हरिहरात्मकम्। यो वै विष्णुः स वै रुद्रो यो रुद्रः स पितामहः एकामूर्तिस्त्रयो देवा रुद्रविष्णु पितामहः वरदालोककर्तारो लोकनाथः स्वयंभुवः अर्धनारीश्वरास्ते तो व्रतं तीव्रं समाशितः यथा जले जलं क्षिप्तं जलमेव तु तद्भवेत् रुद्रं विष्णुः प्रविष्टस्तु तथा रुद्रमयो भवेत् अग्निमग्ने प्रविष्टस्तु अग्निरेव यथा भवेत् तथा विष्णुं प्रविष्टस्तु रुद्रो विष्णुमयो भवेत् रुद्रमग्निमयं विद्यात् विष्णुः सोमात्मकः स्मृतः अग्निष्टोमात्मकं चैव जगत्स्थावरजङ्गमम् कर्तारौ चापहर्तारौ स्थावरस्य चरस्य च जगतः शुभकर्तारौ प्रभो विष्णु महेश्वरौ कर्तृकारणकर्तारौ कर्तृकारणकारकौ भूतभव्यभवौ देवौ नारायण महेश्वरौ एतौ तौ च प्रवक्तारा वेतौ तौ च प्रभामयौ जगतः पालका वेता वेतौ सृष्टिकरौ स्मृतौ एते चैव प्रवर्षन्ते भान्ते भान्ते सृजन्ते च एतत् परतरं गुह्यं कथितं ते पितामह यश्चैनं पठते नित्यं यश्चैनं शृणुयान्नरः प्राप्नोति परमं स्थानं विष्णुरुद्र प्रसादजम् देवौ हरिहरौ स्तुष्ये ब्रह्मणा सह संगतौ एतौ च परमौ देवौ जगतः प्रभवाप्ययौ रुद्रस्य परमो विष्णुश्च परमः शिवः एक एव द्विधा भूतो लोके चरति नित्यशः न विना शङ्करं विष्णुर् न विना केशवं शिवः तस्मादेकत्वमयातौ रुद्रोपेन्द्रौ तु तौ पुरा नमो रुद्राय कृष्णाय नमः संगतचारिणे नमः षडर्धनेत्राय द्विनेत्राय च वै नमः नमः पिङ्गलनेत्राय पद्मनेत्राय वै नमः नमः कुमार गुरवे प्रद्युम्न गुरवे नमः नमो धरणीधराय गंगाधराय वै नमः नमो मयूरपिच्छाय नमः केयूरधारिणे नमः कपालमालाय वनमालाय वै नमः नमस्त्रिशूलहस्ताय चक्रहस्ताय वै नमः नमः कनकदण्डाय नमस्ते व्रतदण्डिने नमश्चर्मनिवासाय नमस्ते पीतवाससे नमोस्तु लक्ष्मीपतये उमायाः पतये नमः नमः खट्वाङ्गधाराय नमो मुसलधारिणे नमो भस्माङ्गरागाय नमः कृष्णाङ्गधारिणे नमः श्मशानवासाय नमोऽस्त्वाश्रमवासिने नमो वृषभवाहाय
नमो गरुडवाहिने नमोऽस्त्वनेकरूपाय बहुरूपाय वै नमः नमः प्रलयकर्त्रे च नमः सृष्टिकराय च नमोऽस्तु बहुरूपाय नमो भैरवरूपिणे विरूपाक्षाय देवाय नमः सौम्येक्षणाय च दक्षयज्ञविनाशाय बलेर्नियमनाय च नमः पर्वतवासाय नमः सागरवासिने नमः सुररिपुघ्नाय त्रिपुरघ्नाय वै नमः नमोऽस्तु नरकघ्नाय नमः कामाङ्गनाशिने पुष्पदन्तविनाशाय नमो मधुविघातिने नमोऽस्त्वन्दकनाशाय नमः कैटभघातिने नमः सहस्रहस्ताय नमो सङ्ख्येयवाहवे नमः सहस्रशीर्षाय बहुशीर्षाय वै नमः दामोदराय देवाय मुञ्जमेखलिने नमः नमस्ते भगवन् विष्णु नमस्ते भगवन् शिव नमस्ते भगवन् देव नमस्ते देव पूजिता नमस्ते सामभिर्गीता नमस्ते यजुर्भिः सह नमस्ते सुरशत्रुघ्ना नमस्ते सुरपूजिता नमस्ते कर्मिणां कर्म नमोऽमितपराक्रम ऋषिकेश नमस्तेस्तु स्वर्णकेश नमोऽस्तु ते इमं स्तवमयो रुद्रस्य विष्णोश्चैव महात्मनः समेत्य ऋषिभिः सर्वैः स्तुतौ तौ सुमहात्मभिः व्यासेन देवाविदुषा नारदेन च धीमता भारद्वाजेन गार्ग्येण विश्वामित्रेण वै तथा विश्वामित्रेण वत्स्येन तथा चैव सुमन्तुना अगस्त्येन पुलस्त्येन दाम्येन च महात्मना यश्चेदं पठते स्तोत्रं नित्यं हरिहरात्मकम् अरोगो बलवांश्चैव जायते नात्र संशय श्रियं च लभते नित्यं न च स्वर्गान् निवर्तते अपुत्रो लभते पुत्रं कन्या विन्दते सत्पतिं गुर्विणे शृणुते यातो वरं पुत्रं प्रसूयते राक्षसाश्च पिशाचाश्च भूतानि च विनायका भयं तत्र न कुर्वन्ति यत्रायं पठ्यते स्तवः इति हरिवंशान्तर्गतं मार्कण्डेय प्रोक्तं हरिहराभिन्नता वर्णन स्तोत्रं सम्पूर्णम्।